येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनेर्वाक्यकारं वरोचनं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयं पूर्णं पाणिनिकाव्यात्मकं शब्दविद्यासम्प्रदायकर्तृभ्यः नमो ऋषिभ्यो। एतावता कर्मकर्तृव्यवस्था कथं भवति इति कारिकासु निरूपितम्। कर्मकर्तृव्यवस्था नाम कर्म एव कर्ता भवति चेत् कथं तत्र प्रयोगाः भवन्ति इति दर्शितम्। कारिकाद्वये निर्वर्त्यादिषु तत्पूर्वम् अनुभूय स्वतन्त्रतां कर्तृन्तराणां व्यापारे कर्म सम्पद्यते ततः तद्व्यापारविवेकेऽपि स्वव्यापारे व्यवस्थितं कर्मापदिष्टान् लभते क्वचित् शास्त्राश्रयान् विधीन् इति कारिकाद्वयेन कर्मकर्तृभावः तत्र कथञ्च व्यवस्था भवति इति अधीतम्। अधुना किं वदति तस्मिन् प्रसङ्गे कर्ता अस्ति कर्तरि विद्यमानः कश्चन व्यापारः अर्थात् प्रेरणव्यापार प्रेरण नाम तण्डुलेषु विक्लेदनव्यापारप्रवर्तनाय सामर्थ्यम् अस्ति। विक्लेदनव्यापारः तत्र भवितुम् अर्हति। काष्ठेषु ज्वलनव्यापारः भवितुम् अर्हति। स्थाल्यां धारणव्यापारः भवितुम् अर्हति। परन्तु ये सर्वेपि व्यापाराः कदा क्रियानिर्वर्तकाः भवन्ति? पाकक्रियानिर्वर्तकाः। पाकक्रियां कदा निष्पादयन्ति? कश्चन कर्ता आगत्य एतान् सर्वान् अपि तस्मिन् कर्मणि यदि योजयति तदा एते पाकक्रियानिष्पादकाः भवन्ति। अतः एतेषां तत्तत् कर्म आधारेण तेषां संज्ञाः अपि कर्मसंज्ञा करणसंज्ञा सम्प्रदानसंज्ञा इति संज्ञाश्च भवन्ति इत्यधीतम्। एवं चेत् कर्ता अस्ति कर्तरि विद्यमानः कश्चन व्यापारः सः अपि कः? प्रेरणमेव अत्र प्रेषणम् इति वदन्ति। प्रेषणव्यापारः सः अस्ति चेत् एतेषां सर्वेषामपि कर्म करण सम्प्रदानादि कर्तृत्वम् आदि कारकत्वं सम्पन्नम् इति तु उक्तम्। एवं कर्तरि विद्यमानः प्रेषणव्यापारः तस्य अविवक्षायां ननु कर्तृप्रेषे निवृत्तेन अधुना शङ्का क्रियते। शङ्कायाः समाधानत्वेन कारिकां वदति। शङ्का का आदौ? एतस्य अवतारिका इति व्यवहारः। अवतारिका नाम एतस्याः कारिकायाः अथवा एतस्य विषयस्य आरम्भे हेतुः कः इति निरूपणम् अवतारिकायां भवति। एवम् अवतारिकाः परिभाषानिरूपणे अपि भवन्ति। परिभाषेन्दुशेखरः इति कश्चन ग्रन्थः, तस्मिन्नपि परिभाषानिरूपणावसरे एवम् एतस्याः परिभाषायाः आरम्भे हेतुः कः इति बोधयति, समस्यां बोधयति। समस्या अवतारिकायां भवति अथवा पूर्वं यदुक्तं तस्य अङ्गीकारे अन्यत्र क्वचित् एवं व्यवस्था भवति अथवा एवं समस्या भवति इति अवतारिकायां भवति। अधुना अत्र किं दर्शयति? कर्तृप्रेषे निवृत्ते तदायत्तं कर्मत्वम् अत्र मा भूत्। कर्तृत्वं तु कथं? कर्तृप्रेषे निवृत्ते कर्ता अस्ति, कर्तरि कश्चन व्यापारः अस्ति, तदा खलु कर्तुः ईप्सिततमत्वात् कर्तरि विद्यमानव्यापारेण अथवा क्रियया आप्तुम् इष्टतमत्वात् एतस्य कर्मसंज्ञा इति पूर्वमधीतं कर्मणः लक्षणनिरूपणावसरे। एवं कर्ता कर्तरि कश्चन व्यापारः तेन व्यापारेण यदिच्छति तत् कुत्र अस्ति इति दृष्ट्वा तस्य कर्मसंज्ञा इत्यधीतम्। सम्प्रति कर्तुः यः व्यापारः प्रेषणव्यापारः तस्य अविवक्षायां कर्मणः एव कर्तृत्वविवक्षायां
कर्मकर्तृभावः भवति पच्यते ओदनः स्वयमेव भिद्यते काष्ठं स्वयमेव इति उदाहरणानि दृष्टानि तत्र कर्तरि विद्यमानस्य प्रेषणव्यापारस्य विवक्षा नास्ति एतेषामेव कर्मसंज्ञकानां कर्तृत्वेन विवक्षायां कर्मवद्भावः कृतः एवं रूपाणि च वाक्यानि च सिद्धानि कर्ता एव नास्ति कर्तरि विद्यमानस्य व्यापारस्य प्रेरणत्वेन विवक्षा एव न कृता तर्हि एतेषां नाम ओदनादीनां कर्मत्वमेव न स्यात् विषयः अवगतो वा कः अत्र विषयः उच्यते इति अवगतो वा सर्वैः अथवा इतोपि अस्पष्टता अस्ति वा पुनः एकवारम् उच्यतां कृपया पूर्वं किम् अधीतं कर्ता कर्म क्रिया कर्तरि एतेषां सर्वेषां कारकाणां प्रवर्तनाय अर्थात् एतेषु द्रव्येषु विद्यमानस्य सामर्थ्यस्य क्रियाप्रतिनिरूपणार्थं यद्यद् या शक्तिरपेक्षते तां शक्तिम् उपयुज्य क्रियां निष्पादयति काष्ठेषु विद्यमानज्वलनं अथवा लेखन्या पत्रं लिखति इति वा यत्किञ्चित् वा भवतु तत्र लेखन्यां विद्यमानस्य लेखनसामर्थ्यस्य उपयोगेन लेखनक्रियां सम्पादयति कर्ता कर्तुः अभावे लेखनी स्वयं गत्वा लिखति इति वक्तुं न शक्यते परन्तु अधुना किं पठितम् अस्माभिः एतस्मात् प्राक् किं पठितं कर्तुः अविवक्षा तदा नाम कर्तरि विद्यमानस्य व्यापारस्य अविवक्षा अर्थात् कर्तरि विद्यमानः यः प्रेरण नाम एतेषु सर्वेषु द्रव्येषु विद्यमानः यः व्यापारः सः एतस्याः क्रियायाः साधने समर्थः भवतु इति धिया एतान् सर्वान् तस्यां क्रियायां योजयति कर्ता तस्य अविवक्षायां कर्मणि विद्यमानस्य व्यापारस्य स्वातन्त्र्येण विवक्षायाम् अथवा कर्मणः कर्तृत्वविवक्षायां कर्मकर्तृभावः भवति ओदनः पच्यते स्वयमेव इत्यादीनि वाक्यानि निष्पन्नानि इति प्राक् दृष्टम् अधुना अवगतं वा विषयः कः इति अवगतो वा एतस्य आन्ध्रभाषायां वा हिन्दीभाषायां वा यथा దానికై అది ఉడుకుతుంది అన్నం దానికై అది ఉడుకుతుంది అని చెప్పి అంటాం वो चावल अपने आप पक रहा है इति वदन्ति वा न वा चावल अपने आप पक रहा है లేదా अथवा अन्यथा यत्किञ्चित् బియ్యం ఉడుకుతుంది అని చెప్పి అంటాం కదా एतादृशेषु प्रसंगेषु वस्तुतः चावल अपने आप पकना सिद्ध होता है क्या कोई वहां पर कर्ता नहीं होता तो ఎవరు కర్త లేకపోతే అక్కడ ఈ బియ్యం దానికే అది ఉడకడం అనేది ఎలా అవుతుంది कोई करता रहना है वहां पर उसको चावल को धोना वगैरह उसमें पानी डालना नीचे आग जलाना ये सब जब मतलब इन सभी वस्तुओं में अपने आप में एक सामर्थ्य होते हुए भी वो स्वतंत्र होकर किसी क्रिया को सिद्ध करने में समर्थ नहीं होते जब तक कर्ता वहां पर नहीं होता ఎప్పటి వరకు కర్త వచ్చి వీటన్నింటినీ ఆ క్రియ చేయడానికి అంటే వండడం అనే క్రియ చేయడానికి వీటన్నింటినీ ప్రేరేపించడో అంటే వాటిని వాటి పనుల్లో నియోగించడో అప్పటి వరకు ఆ క్రియ అనేది సిద్ధించదు अद्य ईषत् प्रादेशिकभाषायाः अधिकः उपयोगः कृतः अन्ये केचन क्लेशम् अनुभवन्ति वा अथवा सर्वैः विषयः अवगतो वा बहुत्र दृष्टं मया पुस्तकं समापितं वा पुस्तकं समापितम् अथवा समाप्यते एवं रीत्या उच्यते किल किं समाप्यते लेखनप्रक्रिया वा पाठनक्रिया वा
का क्रिया? तथा पुस्तकमिति उच्यते तावदेव, पुस्तकं समाप्यते इति। तर्हि अस्पष्टता अस्ति खलु, पुस्तकस्य लेखनं वा पुस्तकस्य पठनं वा पाठनं वा इति क्रियाः काः इति सन्दर्भानुसारेण वयं क्रियां स्वीकर्तुं शक्नुमः। अस्तु। तथा तत्र पुस्तकं पाठयति, पुस्तकं स्वयमेव समाप्तम् इति सामान्यप्रादेशिकप्रभावः सः। పుస్తకం అయిపోయింది, ఏంటది పుస్తకం చెప్పడం అయిపోయింది, పుస్తకस्य పాఠనం సమాప్తం ఇది। अस्तु। सर्वैः अवगतो वा अथवा क्लेशः अस्ति वा एतस्य अवगमने? नूतनः विषयः खलु, अतः असकृत् पृच्छामि। नावगतं चेत् पुनः वदन्तु। सन्ति वा जनाः, न सन्ति वा? अवगतं? तर्हि अग्रे गच्छामि अधुना। एवं सति कर्तरि विद्यमानः यः व्यापारः, व्यापारः कः? एतान् सर्वान् अपि मुख्यप्रधानक्रियायां योजनमेव तत्र विद्यमानः कर्तरि विद्यमानः व्यापारः। सः अस्ति चेत् एतस्य कर्तृत्वं, तण्डुलानां कर्मत्वं, काष्ठानां करणत्वं, स्थाल्याः अधिकरणत्वम् इति तस्मिन् कर्तरि विद्यमान प्रधान व्यापारे एतेषां व्यापाराणां तादृशसम्बन्धेन अन्वयः भवति। नाम कर्तरि विद्यमानः यः पाकानुकूलव्यापारः, तस्य फलं पाकसिद्धिः। पाकसिद्ध्यर्थं पाकः कुत्र भवति इति चेत् तण्डुले भवति इति कृत्वा पाकरूपफलस्य आश्रयत्वात् तण्डुलानां कर्मत्वम्। एवं कर्तरि विद्यमान पाकानुकूलव्यापारे नाम प्रधानव्यापारः यः अस्ति, तस्मिन् प्रधाने व्यापारे काष्ठेषु विद्यमानस्यापि व्यापारस्य उपयोगः वर्तते। सः उपयोगः कर्त्रा क्रियते। कीदृशः सः व्यापारः? ज्वलनव्यापारः। एषः प्रधानव्यापारः, तेषु एते गौणव्यापाराः, अप्रधानव्यापाराः सन्ति। यावत् कर्ता एव अधुना नास्ति इति वदन्ति, नाम कर्तरि विद्यमानप्रेषणव्यापारस्य निवर्तनं। निवर्तनं नाम अभावः अथवा अविवक्षा। तदा एतेषु तण्डुलेषु कर्मत्वमेव न भवति। यावत् एषः कर्ता अस्ति, कर्तरि प्रधानव्यापारः अस्ति, प्रधानव्यापारेण ईप्सितं वर्तते पाकक्रिया, तत्तु ओदने वा तण्डुले वा अस्ति इति कृत्वा तस्य कर्मत्वम् इति पठितं। कर्तरि विद्यमानव्यापारः एव न विवक्षितश्चेत् तण्डुलस्य कर्मत्वं कथम्? स्पष्टम् अधुना? प्रश्नः कः इति अवगतो वा सर्वैः? अग्रे पश्यन्तु। ननु च कर्तृप्रेषे निर्वृत्तेः तदायत्तं कर्मत्वमत्र मा भूत्। तदायत्तं नाम कर्तरि विद्यमानप्रेषणव्यापारेण यत् तण्डुलादीनां कर्मत्वम् आगतं, तस्य अविवक्षायां नाम कर्तरि विद्यमानप्रेषणव्यापारस्य अविवक्षायां तण्डुलादीनां कर्मत्वं मा भूत्। कर्मत्वमेव नास्ति चेत् तस्य कर्तृत्वं, कर्मकर्तृभावः इति कर्तृत्वं कथम् इति प्रश्नः। येन कर्मकर्ता इति व्यपदेशः सः कथं सिद्ध्यति इति प्रश्नः। तथा हि सति प्रधानकर्तरि कर्मणः स्वक्रियायां व्यापारः दृष्टः इति तदभावे कर्मत्ववत् कर्तृत्वमपि कुतः इत्याशङ्क्याः। तथा हि एवञ्च किं प्रश्नः कथं वर्तते? सति प्रधानकर्तरि कर्मणः स्वक्रियायां व्यापारः दृष्टः इति। सति प्रधानकर्तरि नाम चैत्रः अस्ति, तस्मिन् विद्यमाने सति कर्मणः स्वक्रियायां व्यापारः दृष्टः। स्वक्रियायां नाम मृदुत्वसम्पादनक्रियायां व्यापारः दृष्टः इति। तदभावे कर्मत्ववत् कर्तृत्वमपि कुतः?
तदभावे नाम एतस्य प्रधानकर्तुः विद्यमान व्यापाराभावे कर्मत्ववत् कर्तृत्वमपि कुतः तण्डुलादीनां कर्मत्वमेव न भवति चेत् कर्तृत्वमपि कुतः इत्याशङ्क्य आह इति संशयः कृतः तस्य समाधानम् अधुना वदति कारिकायाम् अत्रापि या अन्या व्याख्या अस्ति तत्रापि लिखितं प्रधानीभूतस्वक्रियायाम् अनुकूलः व्यापारः दृष्टः इति तदभावे नाम कस्य अभावः प्रधानकर्तुः अविवक्षारूपे अभावे कर्मत्ववत् कर्तृत्वमपि नोपपद्यते केषां तण्डुलादीनाम् इत्याशङ्क्य इति प्रश्नः कृतः अनन्तरं तस्य निवारणार्थं कारिकां बोधयति किमिति निवृत्तप्रेषणं कर्म स्वक्रियावयवे स्थितं निवर्तमाने कर्मत्वे स्वे कर्तृत्वेव तिष्ठते इति निवृत्तप्रेषणं कर्म स्वक्रियावयवे स्थितं निवृत्तप्रेषणं कर्म नाम निवृत्तप्रेषणं नाम कः अर्थः इति चेत् कर्म इति पृथक् निवृत्तप्रेषणम् इति पृथक् निवृत्तप्रेषणं नाम कः अर्थः प्रेषणं नाम कर्तरि विद्यमानः व्यापारः सः निवृत्तः अर्थात् निर्गतः तादृशः यः अत्र विवक्षितः अर्थः अर्थात् कर्तृः अविवक्षा कर्तरि विद्यमानस्य प्रधानव्यापारस्य अविवक्षा इति अर्थः निवृत्तप्रेषणं नाम चैत्रादिषु कर्तृषु विद्यमान प्रधानव्यापारस्य निवर्तनं निर्गमनं तादृशं यत्र अस्ति तत्र कर्म इव मन्यमानं यद्वर्तते तण्डुलादिकं तस्य स्वक्रियावयवः नाम स्वकीया या क्रिया तण्डुलानां क्रिया का मृदुत्व निर्वृत्ति तस्मिन् मृदुत्व सम्पत्ति इति स्वक्रियावयवे अवस्थितं स्वक्रियावयवे स्थितं नाम कः अर्थः तस्मिन् मृदुत्वरूपव्यापारे स्थितं नाम विद्यमानं कर्मत्वे निवर्तमाने स्वे कर्तृत्वे अवतिष्ठते कर्मत्वे निवर्तमाने कर्मसंज्ञा निवर्तमाने नाम निर्गतः कर्मसंज्ञायाः निर्गमने सति स्वे नाम स्वकीयः यः व्यापारः अप्रधानव्यापारः तस्मिन् कर्तृत्वेन अवतिष्ठते तिष्ठति तस्य स्थितिः भवति इति अर्थः पुनः वदामि निवृत्तप्रेषणं कर्म स्वक्रियावयवे स्थितं कर्मत्वे निवर्तमाने स्वे कर्तृत्वे अवतिष्ठते इति एतस्य अन्वयः कः भावः इति चेत् कर्तुः यः व्यापारः तस्य व्यापारस्य अविवक्षायां कर्मसंज्ञकं यदस्ति तत् स्वकीयव्यापारः यः वर्तते कर्मणः यः कर्मणि विद्यमानः यः व्यापारः तस्मिन् व्यापारे स्थितं विद्यमानं सत् कर्मत्वे निवर्तमाने तस्मिन् स्वकीये व्यापारे विद्यमानं सत् यदा तस्य कर्मत्वं निर्गतं तदा कर्तृत्वे अवतिष्ठते स्वकीये व्यापारे कर्तृत्वेन अवस्थानं तस्य कर्मणः भवति इति एतस्य भावः धात्वर्थानुकूल्येन चेष्टनं कर्तुः प्रेषणं स्वव्यापारः कारकान्तरनियोगलक्षणम्
कारकान्तरविनियोगलक्षणं धात्वर्थानुकूल्येन चेष्टनं कर्तुः प्रेषणं स्वव्यापारः कारकान्तरविनियोगलक्षणं स्वव्यापारः नाम कर्तुः व्यापारः कः कारकान्तरविनियोगलक्षणं कारकान्तराणि नाम अन्यत् कारकम् अन्यानि कारकानि अर्थात् कर्तुः भिन्नानि कारकानि कानि कर्म करण सम्प्रदान अपादान अधिकरण इति कारकान्तरविनियोगलक्षणं कर्तुः लक्षणं तदनभिधीयमाने तदधुना नाभिधीयते कस्मिंश्चित् प्रसङ्गे यथा पच्यते वोदन स्वयमेव अत्र चैत्रस्य अथवा चैत्रे विद्यमानस्य व्यापारस्य धात्वर्थानुकूल्येन चेष्टनं नाम पाकक्रियानुकूल्येन चेष्टनम् अर्थात् तण्डुलादीनां विनियोगः सः यदि अविवक्षितः अनभिधीयमाने अविवक्षिते चैत्र पच्यते वोदन स्वयमेव इत्यादौ निवर्तते नाम निर्गतः कर्त्राश्रयस्य व्यापारस्य कर्तरि प्रत्ययेन अनभिधीयमाने धातुना अनभिधीयमानत्वात् कर्त्राश्रयस्य व्यापारस्य कर्तरि यः व्यापारः सः कर्तरि प्रत्ययेन अनभिधीयमाने कर्तरि प्रत्ययेन नाम कर्तरि प्रयुज्यमानेन प्रत्ययेन अनभिधीयमाने धातुना अनभिधीयमानत्वात् यथा पचति इति वदन्ति चेत् तत्र विद्यमानेन तिङ् इति प्रत्ययेन कर्ता अभिहितः इति वयं ज्ञातुं शक्नुमः कथं तत्र तिङ् इति प्रत्ययः कर्तरि कृतः अतः अनेन प्रत्ययेन कर्तुः अभिधानं वर्तते अतः धातुना तत्र कर्तुः व्यापारः अभिहितः इति ज्ञायते यदि पच्यते इति वदन्ति पच्यते वोदन स्वयमेव इति न अन्यद् वदामि पच्यते इति कर्मणि प्रयोगः एवं यदि अस्ति अथवा गम्यते गच्छति गम्यते इति प्रयोगः तत्र ते इति तिङा कर्मणः विवक्षा अतः धातुना अभिधीयमानः व्यापारः कर्तुः व्यापारः नास्ति इति ज्ञायते इति वदति प्रतीयमानत्वं तु तस्य अद्व्यर्थः पचिः इति भवतु इति भाष्यविरोधात् असङ्गतम् इत्याख्यातम् तानि धात्वन्तराणि इति च वक्ष्यमाणत्वात् विषयविभागेन धात्वर्थता कर्तृव्यापारस्य ग्रन्थकृतः अभिप्रेता तस्मिन् निवृत्ते स्वस्मिन् क्रियावयवे प्रधानक्रियापेक्षया गुणभूते स्वव्यापारे कर्मस्थितं कर्तृतया भूतपूर्वगत्या तस्तु अस्य कर्मव्यपदेशः किं वदति अत्र तानि धात्वन्तराणि नाम कर्तरि प्रयुज्यमानः पचधातुः कर्मणि कर्मकर्तरि यः पचधातुः प्रयुज्यते सः धातुः भिन्नः पूर्वमुक्तः धातुः भिन्नः इति अनन्तरं वदिष्यति अनन्तरं विद्यमानायां कारिकायामेव एतं सिद्धान्तं वदिष्यति अतः अधुना वदति तानि धात्वन्तराणि तानि नाम यत्र एवं पच्यते ओदन स्वयमेव तत्र विद्यमानः पचधातुः भिन्नः पचधातुः ओदनं पचति तत्र विद्यमानः पचधातुः भिन्नः इति अनन्तरं वदिष्यति तत् कथमिति तत्र वयं पठिष्यामः वक्ष्यमाणत्वात् अनन्तरं वदिष्यति इति कारणेन विषयविभागेन धात्वर्थता कर्तृव्यापारस्य ग्रन्थकृतः अभिप्रेता अत्र धातुना अनभिधीयमानत्वात् इत्यादिकम् उक्तं खलु एवं कथं वक्तुं शक्नोति इति प्रश्ने समाधानम् अत्र वदति पच्यते इत्यत्र धातुः पच पचति इत्यत्रापि धातुः पच उभयोः अपि यद्यपि समानरूपत्वं परन्तु अर्थे भेदः अस्ति अतः पचति इत्यत्र विद्यमानपचधातोः अर्थः भिन्नः पच्यते इत्यत्र विद्यमानपचधातोः अर्थः भिन्नः विषयविभागेन नाम एवं धातोः अर्थभेदः वर्तते समानाकारः यद्यपि इति विषयविभागः कृतः अर्थ आधारेण विषयविभागेन धात्वर्थता
कर्तृव्यापारस्य ग्रन्थकृतः अभिप्रेता ग्रन्थकृतः नाम अत्र कः एषः भर्तृहरिः तेन किम् अभिप्रेतम् इति चेत् कर्तृव्यापारस्य अनभिधानम् इति उक्तं खलु कर्तरि प्रत्ययेन अनभिधीयमाने धातुना अनभिधीयमानत्वात् इति उक्तं खलु तत्र एतस्य समन्वयः तस्मिन् निवृत्ते नाम कर्तरि विद्यमानस्य व्यापारस्य निवृत्ते स्वस्मिन् क्रियावयवे प्रधानक्रियापेक्षया गुणभूते स्वव्यापारे स्वस्मिन् क्रियावयवे नाम मृदुत्वव्यापार अथवा निर्वर्तनं पृथक् निवृत्ति पृथक् निर्वर्तनम् इत्यत्र निर् इति वर्तते निवृत्तिनिवर्तनं नाम तत्र नि इति अस्ति उभयोः अर्थभेदः अस्ति निर्वर्तनं नाम निष्पत्तिः निवृत्तिः नाम निर्गमनं ततः निर्गच्छति इति अर्थः तथा अत्र क्रियावयवे प्रधानक्रियापेक्षया गुणभूते स्वव्यापारे नाम तण्डुलानां यः गुणभूतः अप्रधानभूतव्यापारः तस्मिन् व्यापारे कर्म स्थितं कथं कर्तृतया स्थितं कदा तस्मिन् निवृत्ते नाम कर्तरि विद्यमानप्रधानव्यापारस्य निवृत्ते एतस्मिन् अर्थात् तण्डुले अथवा तण्डुलादिषु कर्मसंज्ञकेषु यः व्यापारः तस्य व्यापारस्य स्वकीये व्यापारे कर्तृत्वमपि स्थितं स्वव्यापारे कर्मस्थितं कर्तृतया भूतपूर्वगत्या तर्हि कर्मत्वं तु नास्ति इति चेत् भूतपूर्वगत्या नाम पूर्वं तस्मिन् कर्मत्वम् आसीत् इति पूर्वं विद्यमानं कर्मत्वम् अधुना अत्र व्यपदेशः क्रियते मुख्यव्यवहारः तत्रापि अधुना तु कर्मत्वं नास्ति यद्यपि परन्तु कर्मकर्तृव्यवहारः नाम कर्मत्वं पूर्वमासीत् तस्य अधुना कर्तृत्वेन विवक्षा भूतपूर्वगत्या तस्य कर्मत्वव्यपदेशः इति वदति यद्यपि च कर्तृव्यापारे विवक्षिते स्वक्रियायामेव अवस्थानं सर्वत्र भवति तद्वारेण प्रधानक्रियानिर्वर्तनात् कारकं कर्म इति सामानाधिकरण्याच्च तथापि सामर्थ्यात् अत्र प्राधान्येन अवस्थानं बोद्धव्यम् अत एव कर्तृव्यापारापेक्षस्य कर्मत्वस्य निवृत्तावात्मीये स्वक्रियाविषये कर्तृत्वे अवतिष्ठते इति कर्तृव्यापारापेक्षया पूर्वं कर्म भूत्वा सौकर्यातिशयप्रतिपादनपरतया तदविवक्षायां कर्ता सम्पद्यते इति भवति कर्मकर्ता किं वदति अत्र कर्तृव्यापारे विवक्षिते स्वक्रियायामेव अवस्थानं सर्वत्र भवति तद्वारेण प्रधानक्रिया निर्वर्तनम् यद्यपि कर्तृव्यापारे विवक्षिते कर्तरि विद्यमानः प्रेषणव्यापारः चैत्रादिषु विद्यमानः व्यापारः विवक्षितः तथापि स्वक्रियायामेव अवस्थानं केषां तण्डुलादीनां सर्वत्र भवति तण्डुले विद्यमानं निर्वर्तनव्यापारः काष्ठे विद्यमानज्वलनव्यापारः तेषु एव एतानि भवन्ति तथापि तद्वारेण किमर्थमेवं वदति तत्र विद्यमानव्यापारेण स्वकीयव्यापारेणैव एते किं कुर्वन्ति पाकक्रियादिप्रधानव्यापारं निर्वर्तयन्ति स्पष्टं वा इदं सर्वे अवगच्छन्ति न वा काष्ठादिषु ज्वलनादयः व्यापाराः यद्यपि सन्ति तेषु व्यापारेषु तिष्ठन्तः ते किं कुर्वन्ति प्रधानक्रियां निर्वर्तयन्ति अतः कर्तृव्यापारे विवक्षितेऽपि स्वकीये व्यापारे ये अवस्थिताः एव सन्ति काष्ठादयः किमर्थं तद्वारेण प्रधानक्रियानिवर्तनात् अर्थात्
स्वकीयव्यापारद्वारा एव तण्डुलादयः प्रधानक्रियां निर्वर्तयन्ति इति हेतोः कर्तृव्यापारः विवक्षितश्चेदपि एतेषु द्रव्येषु विद्यमानस्य व्यापारस्य तु अस्तित्वमस्त्येव इति वदन्ति। कारकं कर्म इति सामानाधिकरण्याच्च। कारकं कर्म नाम किम् इति प्रागधीतं। कारकं नाम क्रियानिर्वर्तकं क्रियाजनकं कर्म क्रियां जनयति। कथं? स्वकीयव्यापारेण प्रधानक्रियां जनयति इत्युक्तत्वाच्च कर्तृगतव्यापारे विवक्षिते अपि एतेषु कर्मादिसंज्ञाविशिष्टेषु स्वकीयः व्यापारः अवतिष्ठते एव। तथापि एवं तिष्ठति चेदपि किं सामर्थ्यादत्र प्राधान्येन अवस्थानं बोद्धव्यम्। अत एव कर्तृव्यापारापेक्षस्य कर्मत्वस्य निवृत्तौ आत्मीये स्वक्रियाविषये कर्तृत्वे अवतिष्ठते इति कर्तृव्यापारापेक्षया पूर्वं कर्म भूत्वा सौकर्यातिशयप्रतिपादनपरतया तदविवक्षायां कर्ता सम्पद्यते इति भवति कर्मकर्ता। कर्मकर्ता इति कथं भवति इति बोधयति। यद्यपि प्रधानव्यापारे विद्यमाने एतेषु स्वकीयाः व्यापाराः भवन्ति, तथापि अत्र सामर्थ्यात् प्राधान्येन अवस्थानं कर्मकर्तृव्यवहारे तस्मिन् कर्मणि विद्यमानस्य गुणभूतव्यापारस्य प्राधान्येन अवस्थानं सामर्थ्यात् कथम् इति बोधयति। कर्तृव्यापारापेक्षस्य कर्मत्वस्य निवृत्तौ कर्तृव्यापारापेक्षस्य कर्मत्वस्य कर्मत्वं कदा भवति? कर्तरि विद्यमानव्यापारः अस्ति चेदेव एतेषां कर्मत्वं भवति। अधुना कर्तरि विद्यमानः व्यापारः निवृत्तः नाम गतः। तदा आत्मीये स्वक्रियाविषये नाम आत्मीयः नाम मृदुत्वादि यः स्वकीयः व्यापारः तस्मिन् विषये कर्तृत्वे अवतिष्ठते, कर्तृत्वेन तत्र अवस्थानं भवति इति। नाम स्वकीयक्रियायां ते कर्तृत्वेन अवस्थिताः भवन्ति इति कर्तृव्यापारापेक्षया कर्तरि विद्यमानप्रधानव्यापारे अपेक्षया पूर्वं कर्म भूत्वा पूर्वं तेषां कर्मत्वं तु आसीत् सौकर्यातिशयप्रतिपादनपरतया तण्डुले विद्यमानमृदुत्वरूपसौकर्यातिशयप्रतिपादनार्थं तण्डुलः एव पच्यते कर्तुः अपेक्षां विना इति तत्र विद्यमानमृदुत्वरूपव्यापारस्य अतिशयबोधनार्थं तस्मिन् विद्यमानस्य व्यापारस्य प्रधानेन विवक्षायां तेषां कर्तृत्वं। काष्ठानि पचन्ति इति स्थले काष्ठे विद्यमानज्वलनव्यापारस्य प्रधानत्वेन विवक्षा, अर्थात् काष्ठानि तादृशानि शुष्कानि सन्ति तत्र कर्तुः अपेक्षा एव न भवति ज्वालनस्य इति कृत्वा सौकर्यातिशयप्रतिपादनार्थं तेषु कर्मसंज्ञादिषु विशिष्टेषु पदार्थेषु विद्यमानस्य अप्रधानभूतव्यापारस्य प्रधानत्वेन विवक्षा इति। सौकर्यातिशयप्रतिपादनपरतया तदविवक्षायां कर्ता सम्पद्यते कदा? कर्तृगतप्रधानव्यापारस्य अविवक्षायां सौकर्यादिपरतया एतेषु द्रव्येषु विद्यमानस्य अप्रधानव्यापारस्य विवक्षायां तेषां कर्तृत्वं सम्पद्यते इति कर्मकर्तृव्यवहारः एतेषां सिद्ध्यत्येव इति अयं भावः। न केवलं कर्तृव्यापारस्य विवक्षामात्रे कर्मकर्तृता अपितु स्वव्यापारे स्वातन्त्र्यविवक्षायामपि सत्याम्। कर्तृव्यापारस्य विवक्षायामेव कर्मकर्तृभावः इति न, स्वव्यापारे नाम मृदुत्वसम्पत्ति अथवा निर्वृत्तिव्यापारे तेषां स्वातन्त्र्येण विवक्षायां सत्यामपि कर्तृत्वेन व्यवहारः। ततश्च अप्राप्तानि यगादीनि कर्मकार्याणि कर्मवत्कर्मणा तुल्यक्रियः इति शास्त्रेण प्राप्यन्ते। अतः अधुना कर्तृत्वविवक्षायाम् अप्राप्तादीनि यगादीनि कर्मकार्याणि, ओदनस्य कर्मसंज्ञा अस्ति, तस्य
कर्मणः यदि धातुना विवक्षा क्रियते तदा ओदनः पच्यते ओदनः अथवा चैत्रेण ओदनः पच्यते इति एवं व्यवहारः सिद्ध्यते। अधुना किं वदति तस्यैव कर्मणः कर्तृत्वेन विवक्षा ओदनस्यैव कर्तृत्वेन विवक्षा कर्तृत्वेन विवक्षा चेत् कर्तुः पचधातोः विधीयमानेन प्रत्ययेन अभिधानात् ओदनः पचति इति प्रयोगः स्यात्। अवगच्छन्ति वा? यथा चैत्रः पचति तथा काष्ठानि पचन्ति एतद् ज्ञातुं शक्नुवन्ति। चैत्रः काष्ठैः पचति इति अस्ति। चैत्रः काष्ठैः पचति इति सन्दर्भे काष्ठानां पाकक्रियायां साधनत्वात् करणसंज्ञा करणे तृतीया विभक्तिः अतः चैत्रः काष्ठैः पचति इति सिद्धम्। अधुना काष्ठे विद्यमानस्य ज्वलनव्यापारस्य विवक्षा कर्तुम् इच्छति प्रधानत्वेन अतः काष्ठानि पचन्ति इति सिद्धम्। एतस्मिन् प्रसङ्गे काष्ठानि पचन्ति इति व्यवहारे काष्ठगतकर्तृत्वम् आधारीकृत्य पचन्ति इत्यपि बहुत्वे विवक्षितम् अतः काष्ठानि पचन्ति इति सिद्धम्। पूर्वं चैत्रः पचति काष्ठैः अधुना चैत्रे विद्यमानस्य प्रधानव्यापारस्य अविवक्षा काष्ठगतज्वलनव्यापारस्य प्रधानत्वेन विवक्षा अतः काष्ठस्य कर्तृत्वं काष्ठानां कर्तृत्वं कर्तरि प्रयोगे काष्ठानि पचन्ति इति प्रयोगः सिद्धः। एवं चैत्रः ओदनं पचति चैत्रेण ओदनः पच्यते इति भवतु। एषः सामान्यः विषयः। अधुना ओदनस्य कर्मसंज्ञाविशिष्टस्य कर्तृत्वेन विवक्षा क्रियते तर्हि ओदनः पचति इति प्रयोगः स्यात्। कथं स्यात्? ओदनः पचति इति प्रयोगः स्यात्। यथा काष्ठानि पचन्ति एवं ओदनः पचति इति प्रयोगः स्यात्। परन्तु ओदनः पच्यते इति कर्मणि प्रयोगे यथा रूपं तथा धातोः प्रयोगः दृश्यते। एवं कथं? वस्तुतः कर्तरि प्रयोगे पचति इति स्यात् पच्यते इति कर्मवत् स्वरूपं न स्यात्। अतः तत्र अप्राप्तानि यगादीनि यक् इति प्रत्ययः कर्मणि विवक्षायां भवति सार्वधातुके यक् इति सूत्रेण। आत्मनेपदप्रत्ययाः भावकर्मणोः इति सूत्रेण भावविवक्षायां कर्मणि विवक्षायां च आत्मनेपदसंज्ञकाः प्रत्ययाः भवन्ति। कर्मविवक्षा नास्ति अत्र कर्तरि एव पचति इति प्रयोगः अपेक्षितः। तथापि कर्मवत् कर्मणा तुल्यक्रियः इति पाणिनेः आदेशात् नियमात् अत्र किं भवति? कर्तरि प्रयोगे कर्तव्ये कर्मवत् कार्याणि प्राप्नुवन्ति धातवः इति सिद्धं। कर्मणि यानि कार्याणि उक्तानि यगादीनि तान्यत्रापि भवन्ति चेत् पच्यते इति सिद्धम्। ओदनः पच्यते इति तदुक्तं वार्तिककृता कर्मकर्तरि कर्तृत्वं स्वातन्त्र्यस्य विवक्षितत्वात् इति। तत्र परायत्तोपजनेऽपि भिदादौ कुसूलादेः अनन्तरम् अन्यस्य उदाहरणं दर्शयति। भवतु एतावत् एतस्य व्याख्या भवतु। अनन्तरम् अन्यां कारिकां पुनः वयं श्वः पठिष्यामः।